दशमस्कन्धः अथाष्टात्रिंशोऽध्यायः 38th chapter from sloka 22. न तस्य कश्चिद्दयितः सुहृत्तमो न चाप्रियो द्वेष्य उपेक्ष्य एव वा तथापि भक्तान् भजते यथा तथा सुरद्रुमो यद्वपु यद्वद् उपाश्रितोऽर्थदः जाग्रजो मावनतं यदुत्तमः मयन् परिष्वज्य गृहीतमञ्जलो गृहं प्रवेश्य आप्तसमस्तसत्कृतम् सम्प्रक्ष्यते कंसकृतं स्वबन्धुषु श्रीशुक उवाच इति सञ्चिन्तयन् कृष्णम् स्वपल्कतनयोध्वनि रथेन गोकुलं प्राप्तः सूर्यश्च अस्तगिरिं नृप पदानि तस्याखिललोकपालकिरीटजुष्टामलपादरेणोः ददर्श गोष्ठे क्षितिकौतुकानि विलक्षितानि अब्जयवाङ्कुशाद्यैः तद्धर्शनाह्लादविवृद्ध सम्भ्रमः प्रेम्णा ऊर्ध्वरोम अश्रुकलाकुले क्षणः रथात् अवस्कन्ध्य सत्तेष्वचेष्टत प्रभोः अमूल्यङ्घ्रिरजांस्य वो इति
स्यहोदिति प्रभोः अमूल्यङ्घ्रिरजां स्यहोदिति तद्दर्शनाद्यागविवृद्धसम्भ्रमः प्रेम्णा ऊर्ध्वरोम अश्रुकलाकुलेक्षणः रथागवस्कन्ध्यसतेष्वचेष्टः प्रभोः अमूल्यङ्घ्रिरजां स्यहोदिति देहमृतामियानर्थः देहमृतामियानर्थः त्वादम्भं भियं शुचम् सन्देशाद्यो हरे लिङ्गदर्शनश्रवणादिभिः ददर्श कृष्णं रामं च तदे गोदोहनं गतौ पीतनीलाम्बरधरो शरदम्बुरुहे क्षणौ कृष्णं रामं च गोदोहनं गतौ पीतनीलाम्बरधरो शरदम्बुरुहे क्षणौ किशोरौ श्यामलश्वेतौ श्रीनिकेतौ बृहद्भुजौ मुखौ सुन्दरवरौ बालद्विरद विक्रमौ श्रीनिकेतो बृहद्भुजौ सुमुखौ सुन्दरवरौ बालद्विरदविक्रमौ गजवज्राकुशाम्भोजैः चिह्नितैरङ्घ्रिभिर्व्रजम् शोभयन्तौ महात्मानो शोभयन्तो महात्मानो अनुक्रोशस्मिते क्षणौ अनुक्रोशस्मिते भगवद्राङ्कुशाम्भोजैः चिह्नितैरङ्घ्रिभिर्व्रजम् शोभयन्तो महात्मानो अनुक्रोशस्मिते क्षणौ उदाररुचिरक्रीडौ तद्विनौ वनमालिनौ पुण्यगन्धानुलिप्ताङ्गौ नातौ विरजवाससौ प्रधानपुरुषौ आद्यौ जगद्धेतु जगत्पति अवतीर्णो जगत्यर्थे स्वांशेन बलकेशवौ प्रधानपुरुषो आद्यो जगद्धेतु जगत्पति अवतीर्णो जगत्यर्थे स्वांशेन बलकेशवो विशोवितिविदाराजन्
विधिविराराजन् वाणौ प्रभया स्वया कुर्वाणो प्रभया स्वया कुर्वाणो प्रभया स्वया यथा मारकतः शैलः यथा मारकतः शैलः यथा मारकतः शैलः रौप्यश्च कनकाचितौ रौप्यश्च कनकाचितो रौप्यश्च कनकाचितो विश्वामितिविराराजन् कुर्वाणो प्रभया स्वया यथा मारकतः शैलः रौप्यश्च कनकाचितो रथातूर्णमवप्लुत्य रथातोर्णमवप्लुत्य रथातोर्णमवप्लुत्य सो क्रूरः स्नेहविह्वलः सो क्रूरः स्नेहविह्वलः सो क्रूरः स्नेहविह्वलः पपात चरणोपान्ते पादचरणोपान्ते पपादचरणोपान्ते दण्डवद् रामकृष्णयोः दण्डवद्रामकृष्णयोः रथातोर्णमवप्लुत्य सो क्रूरः स्नेहविह्वलः पपादचरणोपान्ते दण्डवद्रामकृष्णयोः भगवद्दर्शनाह्लाद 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 बाष्पपर्याकुलेक्षणः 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 तिलकाचिताङ्ग औत्कण्ठ्यात् पुलकाचिताङ्ग औत्कण्ठ्यात् पुलकाचिताङ्ग औत्कण्ठ्यात् स्वाख्यानेनाशकन् नृप स्वाख्यानेनाशकन् नृपा स्वाख्यानेनाशकन् नृपा भगवद्दर्शनाह्लाद बाष्पपर्याकुलेक्षणः पुलकाचिताङ्ग औत्कण्ठ्यात् स्वाख्यानेनाशकन् नृपा भगवान् तम् अभिप्रेत्य भगवान्तम् अभिप्रेत्य भगवान्तम् अभिप्रेत्य रथाङ्गाङ्कितपाणिना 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 परिरेभेभ्युपाकृष्य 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 प्रीतः प्रणतवत्सलः प्रीतः प्रणतवत्सलः प्रीतः प्रणतवत्सलः भगवान्तम् अभिप्रेत्य रथाङ्गाङ्कितपाणिना परिरेभेभ्युपाकृष्य प्रीतः प्रणतवत्सलः सङ्कर्षणश्च प्रणतम् कर्षणश्च प्रणतम् सङ्कर्षणश्च प्रणतम् उपगुह्य महामनाः उपगुह्य महामनाः उपगुह्य महामनाः गृहीत्वा पाणिना पाणि गृहीत्वा पाणिना पाणि गृहीत्वा पाणिना पाणि अनयत्सानुजो गृहम् अनयत्सानुजो गृहम् अनयत्सानुजो गृहम् सङ्कर्षणश्च प्रणतम् उपगुह्य महामनाः गृहीत्वा पाणिना पाणि अनयत्सानुजो गृहम् दृष्ट्वाथ स्वागतं तस्मै पृष्ट्वाथ स्वागतं तस्मै पृष्ट्वाथ स्वागतं तस्मै निवेद्य च वरासनम् निवेद्य च वरासनम् निवेद्य च वरासनम् प्रक्षाल्य विधिवत् पादौ प्रक्षाल्य विधिवत्पादौ प्रक्षाल्य विधिवत्पादौ मधुपर्क अर्हणमाहरत् मधुपर्क अर्हणमाहरत् मधुपर्क अर्हणमाहरत् पृष्ट्वाथ स्वागतं तस्मै निवेद्य च वरासनम् प्रक्षाल्य विधिवत्पादौ मधुपर्क अर्हणमाहरत् निवेद्य गां च अतिथये निवेद्यगां च अतिथये निवेद्यगां च अतिथये संवाह्य श्रान्तमादृतः संवाह्य श्रान्तमादृतः संवाह्य श्रान्तमादृतः
बहुगुणं मेध्यम् अन्नं बहुगुणं मेध्यम् अन्नं बहुगुणं मेध्यम् श्रद्धयोपाहरद्विभुः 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 विवेद्यतां च अतिशये संवाह्य श्रान्तमामृतः अन्नं बहुगुणं मेध्यम् श्रद्धयोपाहरद्विभुः तस्मै भुक्तवते प्रीत्या तस्मै भुक्तवते प्रीत्या तस्मै भुक्तवते प्रीत्या रामः परमधर्मवित् रामः परमधर्मविद रामः परमधर्मविद मुखवासे गन्धमाल्यैः मुखवासे गन्धमाल्यैः मुखवासे गन्धमाल्यैः परां प्रीतिं व्यधात् पुनः प्रीतिं यथात् पुनः परां प्रीतिं यथात् पुनः तस्मै भुक्तवते प्रीत्या रामः परमधर्मविद सुखवासे गन्धमाल्यैः परां प्रीतिं यथात् पुनः अप्रच्छ सत्कृतं नन्दः प्रच्छसत्कृतं नन्दः अप्रच्छसत्कृतं नन्दः कथं स्थनिरनुग्रहे संस्थानिरनुग्रहे कथं स्थानिरनुग्रहे हंसे जीवति दाशार्ध हंसे जीवति दाशार्ह हंसे जीवति दाशार्ह कौनपाला इवावयः नपाला इवावयः गौनपाला इवावयः प्रच्छसत्कृतं नन्दः कथं स्थनिरनुग्रहे हंसे जीवति दाशार्ह गौनपाला इवावयः यो वधीत् स्वस्वमुत्सोकान् गोवधेत् स्वस्वसुस्तोकान् गोवधेत् स्वस्वसुस्तोकान् रोषन्त्या असुतृप्खलः रोषन्त्या असुतृप्खलः रोषन्त्या असुतृप्खलः किन्नुस्वित्तत्प्रजानां वः किन्नुस्वित्तप्रजानां वः किन्नुस्वित्तप्रजानां वः कुशलं विमृशामहे कुशलं विमृशामहे कुशलं विमृशामहे गोवधेत् स्वस्वसुस्तोकान् रोषन्त्या असुतृप्खलः किन्नुस्वित्तप्रजानां वः कुशलं विमृशामहे युद्धं सुनृतया वाचा इत्थं सोनृतया वाचा इत्थं सोनृतया वाचा नन्देन सुसभाजितः नन्देन सुसभाजितः नन्देन सुसभाजितः क्रूरः परिपृष्टेन अक्रूरः परिपृष्टेन अक्रूरः परिपृष्टेन जहो अद्य परिश्रमम् अद्य परिश्रमम् जहो अद्य परिश्रमम् इत्थं सोनृतया वाचा नन्देन सुसभाजितः अक्रूरः परिपृष्टेन जहो अद्य परिश्रमम् इति श्रीमद्भागवते महापुराणे श्रीमद्भागवते महापुराणे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे अक्रूरागमनं नाम अष्टास्त्रिंशोऽध्यायः पूर्वार्धे अक्रूरागमनं नाम अष्टात्रिंशोऽध्यायः पूर्वार्धे अक्रूरागमनं नाम अष्टात्रिंशोऽध्यायः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे अक्रूरागमनं नाम अष्टात्रिंशोऽध्यायः श्रीहरये